आर्याद्विशति त्रयोदश प्राकारः वैडूर्यमयः। भजे श्रीचक्रमध्यस्थां दक्षिणोत्तरयोः सदा श्यामा वाताळि संसेव्यां भवानीं ललिताम्बिकाम्। तस्योदीच्यामहरिति स्तबकितसुषमावलीढवियदन्तः वैढूर्यरत्नरचितो वैमल्यं दिशतु चेतसो वर्णः। अधिमध्यमेतयोः पुनः रम्भाचरणावलम्बितस्वान्तान् कर्कोटकादिनागान् कलयामः किञ्च बलिमुखाननुजान्। गन्धवः सङ्ख्ययोजन दूरे गगनोध्वजाङ्घिकस्तस्य वासनमणिप्रणीतो वरुणो बहलयतु वैदुषीं विशदाम्। मज्जक्षोण्यामनयोर्महेन्द्रनीलात्मकानि च सरांसि शातोदरी सहायान् भूपालानपि पुनः पुनः प्रणुमः। आसुगयोजनदूरे तस्योर्ध्वं कान्तिधवलितदिगन्तः मुक्ता विरचितगात्रो मुहुरस्माकं मुदे भवतु वप्रः। आवृत्योरधिमध्यं पूर्वस्यां दिशि पुरन्दर श्रीमान् आभ्रमुविटाधिरूढो विभ्रममस्माकमनिशमातनुतात्। तत्कोणे व्यजनसृक्तोमर पात्रस्रुवन्नशक्तिधरः स्वाहा स्वधा समेतः सुखयतु मां हव्यवाहनः सुचिरम्। दक्षिणदिगान्तराले दण्डधरो नीलनीरदच्छायः त्रिपुरापदाब्जभक्तस्थिरयतु मम निखिलमं हसाम्निकरम्। तस्यैव पश्चिमायां दिशि दलितेन्दीवरप्रभास्यामः खेटासि यस्ति धारी खेदानपनयतु यातु धानो मे। तस्या उत्तरदेशे धवलाङ्गो विपुलझुषवरारूढः पाशामुधातपाणिः पाशी विदलमतु पाशजालानि। वन्दे तदुत्तरहरित्कोणे वायुञ्चमोरुवरवाहं कोरकिततत्त्वबोधान् गोरक्षप्रमुखयोगिनोऽपि मुहुः। तरुणीरिढाप्रधाना तिस्रो वा तस्य कृतवासा प्रत्यग्रकापीशायन पानपरिभ्रान्तलोचनः कलये। तल्लोकपूर्वभागे धनदं ध्यायामि श्रेवधिकुलेशम् अभिमणिभद्रामुख्यान् अम्बाचरणावलम्बिनो यक्षान्। तस्यैव पूर्वसीमनि तपनीया रचितगोपुरे नगरे कात्यायनी सहायं कलये सीतां सुखण्डचूडालम्। षोडश तत्पुरषोडशवर्ण स्थलभाजस्तरुणचन्द्रचूडालान् रुद्राध्याये पठितान् रुद्राणि सहचरान् रुजे रुद्रान्। पवमानसङ्ख्ययोजन दूरे बालतृणमेचकस्तस्य सालो मरकतरचितः सम्पदमचलां श्रियं च पुष्णातु। आवृतियुग्मान्तरतो हरितमणिमेचके देशे
हाटकताळी विपिनं हालाघटघटितबिटपमाकलये तत्रैव मन्त्रिणी गृह परिणामं तरलकेतनं सदनं मरकतसौधमनोज्ञं दज्जादायुंषि दण्डनाथायाः सदने तत्र हरिन्मणि सङ्घटिते मण्डपे शतस्तम्भे कात्तस्वरमये पीठे कनकमयाम्बुरुह कर्णिका मध्ये बिन्दुत्रिकोणवर्तुल षडस्रवृत्तद्वयान्विते चक्रे सञ्चारिणी दशोत्तरशतार्न मनुराजकमलकलहंसी कोलवदना कुशेशय नयना कोकारिमण्डितशिखण्डा संतप्त काञ्चनाभा सञ्जारुणचैलसंवृतनितम्बा हलमुसलशङ्खचक्रां कुशपाशाभयवरस्फुरितमस्ता कूलङ्कषानुकम्पा कुङ्कुमजम्भालितस्तना भोगा धूर्तानामतिदूरा वार्ता शेषावलग्नकमनीया आर्ताळी शुभदात्री वार्ताळी भवतु वाञ्छितार्थाया तस्याः परितो देवी स्वप्नेऽस्युन्मत्तभैरवी मुख्याः प्रणमति जम्भिन्याज्जा भैरववर्गांश हेतुकप्रमुखान् 110 అక్షరముల బృహద్వారాహి మంత్రము. ఐం నమో భగవతి వార్తాళి వార్తాళి వారాహి వారాహి వరాహముఖి వరాహముఖి అంధే అంధిని నమ రుంధే రుంధిని నమ జంభే జంభిని నమ మోహే మోహిని నమ స్తంభే స్తంభిని నమ సర్వదుష్ట ప్రదుష్టానాం సర్వేషాం వాక్చిత్తచక్షుర్ముఖగతి జిహ్వా స్తంభనం కురు కురు శీఘ్రం వశ్యం కురు కురు టహ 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 हुं फट् स्वाहा पूर्वोक्त संख्ययोजन दूरे भूयां सुपाटलस्तस्य विद्रावयतु मदार्तिं विद्रुमसालो विशङ्कटद्वारः आवरणयोरहर्निश मन्तरभूमौ प्रकाशशालिन्याम् आसीनमम्बुजासनमभिनव सिन्धूरगौरमहमीडे वर्णस्य तस्य मारुत योजनतो विपुलगोपुरद्वारः सालो नानारत्नैः सङ्घटिताङ्गः कृषिष्टमधभीष्टम् अन्तरकक्ष्यामनयो रविरलशोभापि चण्डिलोद्देशां माणिक्यमण्डपाभ्यां महतीमधिहृदयमनिशमाकलये तत्र स्थितं प्रसन्नं तरुणतमालप्रवालकिरणाभं कर्णावलम्बिकुण्डलकन्दलिताभीषु कवचितकपोलम् शोणाधरं शुचिस्मित मेणाङ्कसुवदनमेदमानकृपं मुग्धेन मदविशेषकमुद्रितनिटलेन्दुरेखकारुचिरम् नाळीकदलसहोदर नयनां नयनाञ्चलघटितमनसिञ्जाकूतं कमलाकठिनपयोधर कस्तूरी सृणपङ्किलोरस्कम् चाम्पेयगन्धिकैस्यं शम्पासब्रह्मचारिकौसेयं श्रीवत्सकौस्तुभधरं श्रितनरक्षाणु धुरीण चरणाब्जम् कम्बुः सुदर्शन विलस करपद्मं कण्ठलोलवनमालं मुचुकुन्दमोक्षफलदं मुकुन्दमानन्दकन्दमवलम्बे
तद्वरणोत्तरभागे तारापतिबिम्बचुम्बिनिजशृङ्गं विविधमणिगणपुटितो वितरतु सालो विनिर्मलां दिशणाम् प्राकारद्वितयान्तर कक्ष्यां पृथुरत्ननिकरसङ्कीर्णां नमत सहस्रस्तम्भकमण्डपनाम्नातिविसृतां भुवने प्रणुमस्तत्र भवानी सहचरमीशानबिन्दुकण्डधरं शृङ्गारनायिकामनुशीलनभाजोऽपि भृङ्गिनन्दिमुखान् तस्यै नवाहयोजन दूरे वन्दे मनोमयं वप्रम् अङ्कुरन्मणिकिरणाम् अन्तरकक्ष्यां च निर्मलामनयोः तत्रैवामृतवापीं तरलतरङ्गावलीढतटयुग्मां मुक्तामयकलहंसीं मुद्रितकनकारविन्दसन्दोहाम् शक्रोवलयमयभृङ्गीं सङ्गीतोन्मेषघोषितदिगन्तां काञ्चनमयाङ्गविलसत्कारण्डवषण्ढताण्डव मनोज्ञाम् कुरुविन्दात्मकहरल्लक कोरकसुषमासमूहपाटलितां कलये सुधास्वरूपं कन्दलितामन्दकैरवामोदाम् तद्वासिकान्तराळे तरले मणिपोतसीं निविहरन्तीं सिन्धूरपाटलाङ्गीं सितकिरणाङ्कुरकल्पितवतंसाम् सर्वेन्दुसदृशवदनां पल्लवशोणाधरस्फुरितहासां कुटिलकबरीं कुरङ्गी शिशुनयनां कुण्डलस्फुरितगण्डाम् निकटस्थपोतनिलया शक्तिस्तयविधृतहेमशृङ्गजलैः परिषिञ्चन्ती सरितः तारां कारुण्यगर्वितां वन्दे प्रागुक्तसङ्ख्ययोजन दूरे प्रणमामि बुद्धिमयि शालाम् अनयोरन्तरकक्षामष्टापदमेदिनीं रुचिराम् कादम्बरी निधानां कलयाम्यानन्दवापिकां तस्यां शोणास्मनिवह निर्मितसोपानश्रेणिशोभमानतटीम् माणिक्यतरणिनिलयां मध्ये तस्यामदारुणकपोलम् अमृते सीच्यभिधानाम् अन्तः कलयामि वारुणीं देवीम् सौवर्णके निपातन हस्ता सौन्दर्यगर्विता देव्यः तत्पुरतस्थितिभाजो वितरं तस्माकमायुषां वृद्धिम् तस्य वृषधस्वयोजन दूरे हङ्कारसालमतितुङ्गां वन्दे तयोश्च मध्ये कक्ष्यां पवमानाम् विनुमो विमर्शवापीं सौषुम्नसुधास्वरूपिणीं तत्र वेलातिलङ्घ्य वीचीकोलाहलभरितकूलवनवाटीम् तत्रैव सलिलमध्ये तापिञ्च दलप्रपञ्चसुषमाभां श्यामलकञ्चुकलसितां श्यामाविट बिडम्बडम्बरहरास्याम् आभुग्नमसृणचिल्ली हसिताङ्गयुग्मशरकार्मुकविलासां मन्दस्मिताञ्चितमुखीं मणिमयताटिङ्कमण्डितकपोलाम् कुरुविन्दतरणिनिलयां कुलाचलस्पर्धिकुचनमन्मज्जां कुङ्कुमनिलुप्तगात्रीं कुरुकुल्लां मनसि कुर्महे सततम्
तत्सालोत्तरभागे भानुमयं वप्रमाश्रये दीप्रं मध्यं च विपुलमनयोर्मन्ये विश्रान्तमातपोद्गारम् तत्र कुरुविन्दपीठे तामरसे कनककर्णिकाघटिते आसीनमरुणवासस मम्लानप्रसवमालिकाभरणम् चक्षुष्मती प्रकाशन शक्तिच्छाया समारचितकेलिं माणिक्यमुकुटरम्यं मन्ये मार्ताण्डभैरवं हृदये इन्दुमयसालमीडे तस्योत्तरतः तुषारगिरिगौरम् अच्यन्तशिशिरमारुतमनयोर्मध्यं च चन्द्रिकोद्गारम् तत्र प्रकाशमानं तारानिकरैः परिष्कृतो देशम् अमृतमयकान्तिकन्दलमन्तः कलयामि कुन्दसितमिन्दुम् शृङ्गारसालमीडे शृङ्गोलसितं तदुत्तरे भागे मध्यस्थले तयोरपिमपि तां शृङ्गारपूर्विकां परिखाम् तत्र मणिनौ स्थिताभिषु तपनीया विरचिताग्निहस्ताभिः शृङ्गारदेवताभिः सहितं परिकाधिपं भजे मदनम् पञ्चविंशः प्राकारं शृङ्गारमयः वर्णन सम्पूर्णम् शरदिन्दुविकासमन्दहासां स्फुरदिन्दीवरलोचनाभिरामाम् अरविन्दसमानसुन्दरास्याम् अरविन्दासनसुन्दरीम् उपासे हरिः ओं तत्सत् ओं శాంతి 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 ఆర్యాద్విశతిలో 25 పాకారముల వర్ణనము సంపూర్ణం सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते श्रीमात्रे नमः।